भव्याय कार्याय बद्धाकटीयम् भव्याय कार्याय बद्धाकटीयम् आमाशिषं देहि तत्पूर्तये अजयाञ्च विश्वस्य देहि शक्तिम् क्षीरं जगद्येन नम्रं भवे तञ्चैव्यत्कण्टकाकीर्णमार्गम् स्वयं स्वीकृतन्नः सुखं कारयेत् समुत्कर्षनिःश्रेयसस्यैकमुग्रम् परं साधनं नाम वीरव्रतम् परं साधनं नाम वीरव्रतम् तदन्तः सपुरत्वक्षया ध्येयनिष्ठा तदन्तः सपुरत्वक्षया ध्येयनिष्ठा तदन्तः प्रजागर्भुति प्रानिशम् तदन्तः प्रजागर्भुति प्रानिशम् विजेत्रे जना संहता विजेत्रे जना संहता विधायस्य धर्मस्य संरक्षणम् परं वै भवन्नेतु मे तत्स्वराष्ट्रम् परं वै भवन्नेतु मे तत्स्वराष्ट्रम् समर्था भवत्वाशिषा ते विषम् भारत माता की जय।